ॐ श्रीरामाष्टकम्। सुग्रीवमित्रं परमं पवित्रं सीताकलत्रं नवमेघगात्रं कारुण्यपात्रं शतपत्रनेत्रं श्रीरामचन्द्रं सततं नमामि। संसारसारं निगमप्रचारं धर्मावतारं हृतभूमिभारं सदा विकारं सुखसिन्धुसारं श्रीरामचन्द्रं सततं नमामि। लक्ष्मीनिवासं जगतां निवासं लङ्काविनाशं भुवनप्रकाशं भूदेववासं शरदिन्दुहासं श्रीरामचन्द्रं सततं नमामि। मन्दारमालं वचने रूपालं गुणैर्विकालं हतसप्ततालं काव्यादकालं सुरलोकपालं श्रीरामचन्द्रं सततं नमामि। वेदाङ्गगानं सकलैः समानं कृतारिमानं त्रिदशप्रदानं गजेन्द्रमयानं विगतावसानं श्रीरामचन्द्रं सततं नमामि। श्यामाभिरामं नयनाभिरामं गुणाभिरामं वचनाभिरामं विश्वप्रणामं कृतभक्तकामं श्रीरामचन्द्रं सततं नमामि। लीलाशरीरं रणरिङ्गधरं विश्वैकसारं रघुवंशहारं गम्भीरनादं जितसर्वनावादं श्रीरामचन्द्रं सततं नमामि। खले कृतान्तं सजने विनीतं समोपगीतं मनसा प्रतीतं रागेण गीतं वचनादधीतं श्रीरामचन्द्रं सततं नमामि। श्रीरामचन्द्रस्य पराष्टकं त्वां मायेरितं देवि मनोविशुद्धये पठन्ति शृण्वन्ति गृह्णन्ति भक्ता ते स्वीयकामान् प्रलभन्ति नित्यम्। इति आनन्दरामायणान्तर्गत श्रीरामाष्टकम्। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम।